ओम श्री परमात्मने नमः। अत प्रथमोऽध्यायः अर्जुन विषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः। मामकाः पाण्डवाश्चैव किम कुर्वत सञ्जय। संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तथा। आचार्यमुपसंगम्य राजा वचनमब्रवीत्। पश्यैतान् पाण्डुपुत्राणाम् आचार्यमहतीं चमुं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा मगेश्वासाः भीमार्जुनसमायुद्धि। युयुद्धानो विराटश्च द्रुपदश्च महारथः। दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान्। पुरुजित्कुन्दिभोजश्च सैव्यश्च नरपुङ्गवः। युद्धामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान्। सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। अस्माकं तु विशिष्टायै धान्नि भोधद्विजोत्तम। नायका मम सैन्यस्य सैन्यार्थं तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः। अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च। अन्ये च बहवः शूराः मदर्थे त्वक्तजीविताः। नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। अपर्यातं तदस्माकं बलं भीष्माभिरक्षितं। पर्याप्तं स्थितमे एकं बलं भीमाभिरक्षितं। अयनेषु च सर्वेषु यथा बाहमवस्थिताः। भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षः कुरुवृत्तः पितामहः। सिंहनादौ विनद्योचैः शङ्कं धत्मौ प्रतापवान्। ततः शङ्काश्च भैर्यश्च पणवानककोमुकाः। सहसैवाभ्यन्यन्त शशब्दस्तु मुलोऽभवत्। ततस्वेतैर्हयैर्युक्ते महति स्यन्तने स्थितौ। माधवः पाण्डवश्चैव दिव्यौ शङ्कौ प्रदध्मतुः। पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः। पौण्ड्रं धत्मौ महाशङ्कं भीमकर्मा वृकोदरः। अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः। नकुलसहदेवश्च सुघोषमणिपुष्पकौ। काश्यश्च परमेश्वासः शिखण्डी च महारथः। दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः। द्रुपदो द्रौपदेयाश्च शर्वशः पृथिवीपते। सौभद्रस्म महाबाहुः शङ्कं धत्मुः पृथक् पृथक्। सघोषो धातराष्ट्राणां हृदयानि उद्यदारयत्। नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन्। अर्थौ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपिध्वजः। प्रवृत्ते शस्त्रसम्पादे धनु
धनुरुद्धेम्य पांडवः ऋषिकेशं सदा वाक्यं मिदमाह महीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेऽच्युत यावदेतान् निरीक्षेहं योद्धकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे। योत्स्य कामानवेक्षेहं ययेतेऽत्र समागताः धातराष्ट्रस्य दुर्बुद्धेः प्रियचिकीषवः युद्धे प्रियचिकीषवः। सञ्जय उवाच एवमुक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्। भीष्मद्रोणप्रमुखतः सर्वेषां च महीषिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति। तत्र पश्य स्थितान् पार्थः पितृन्नत पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुपयोरपि। तान् समीक्षय स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परया विष्टः विषीदन्निदमब्रवीत्। अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखञ्च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते। गाण्डीवं संसते हस्तात् त्वच्छैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः। निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोन् पश्यामि हत्वा स्वजनमाहवे। न काङ्क्षे विजयं कृष्ण न च राज्यं शुकानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा। एषा मत्ते काङ्क्षितन्नः राज्यं भोगाः सुखानि च। तयि मे वस्तिता युद्धे प्राणांस्तक्त्वा घनानि च। आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः शालाः सम्बन्धिनस्तथा। एतान् हन्तुमिच्छामि घनतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किन्नु महि कृते। निहत्य धार्धराष्ट्रान्नः का प्रीति स्या जनार्दन। पापमेवा श्रये तस्मान् हद्वैतानाथतायिनः तस्मान्नाहार्वयं हन्तुं धातराष्ट्रान् स बान्धवान्। स्वजनं हि कथम् हत्वा सुखिनः श्याम माधव। कथं कथन्न ज्ञेयमस्माभिः पापादस्मान्न वर्तितुं कुलक्षयकृतं दोषं प्रिय प्रपश्यद्भिर्जनार्दन। कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम्
अधर्मो विभवत्युत अधर्मो विभव कृष्ण प्रतुष्यन्ति कुलस्त्रियः स्त्रीषु दुस्तासु वा स्मेयः जायते वर्ण संकरः शंकरो नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदरक्रियाः दोषैरेतैर्कुलज्ञानां वर्णशङ्करकारकैः उत्साध्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतौ वासः भवतीत्यनुशुश्रुम अहो भतमहत् पापं कर्तुं व्यवसिता वयं यद्राज्यं शुकलोभेन हन्तुं स्वजनमुद्यता यदि माम प्रतीकारं अशस्त्रशस्त्रपाणये धातराश्चारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनस्तङ्के रथोपस्तु उपासित उपाविशत् विसृज्य सचरं चापम् शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः।